गुरुभ्यो नमः। हरिः ॐ। अन्नपदेन्नस्य अन्नपद इत्यन्नपदेः अन्नस्य नः नो देहि देह्यनमीवस्य अनमीवस्य सुष्मिणः सुष्मिण इति सुष्मिणः प्रप्रदातारम् प्रदातारं दारिषः प्रदातारमिति प्रदातारम् तारिष ऊर्जम् ऊर्जन्नः नो देहि देहि द्विपदे द्विपदे चतुष्पदे द्विपद इति द्विपदे चतुष्पद इति चतुः पदे उदु उद्वा त्वा विश्वे विश्वे देवाः देवा अग्ने अग्ने भरन्तु भरन्तु चित्तिभिः चित्तिभिरिति चित्तिभिः सनः नो भव भव शिवतमः शिवतमः सुप्रतीकः शिवतम इति शिवतमः सुप्रतीको विभावसुः सुप्रतीक इति सुप्रतीकः विभावसुरिति विभावसुः प्रेत इदग्ने अग्ने ज्योतिष्मान् ज्योतिष्मान् याहि याहि शिवेभिः शिवेभिरर्चिभिः अर्चिभिस्त्वम् अर्चिभिरित्यर्चिभिः त्वमिति त्वम् बृहद्भिर्भानुभिः बृहद्भिरिति बृहद्भिः भानुभिर्भासन् भानुभिरिति भानुभिः भासन्मा मा हिगुंसीः हिगुंसीस्तनुवा तनुवा प्रजाः प्रजा इति प्रजाः समिधाग्निम् समिधेति समिधा अग्निं दुवस्यत दुवस्यत घृतैः घृतैर्बोधयत बोधयतातिथिम् अतिथिमित्यतिथिम् आस्मिन् अस्मिन् हव्या हव्या जुहोतना जुहोतनेति जुहोतना प्रप्रायम् प्रप्रेति प्रा अयमग्निः अग्निर्भरतस्य भरतस्य शृण्वे शृण्वे वीयते यत्सूर्यः सूर्यो न रोचते रोचते बृहत् बृहद्भाः भा इति भाः अभियः यः पूरुं पूरुं पृतनासु पृतनासु तस्थौ तस्थौ धीदाय धीदाय दैव्यः दैव्यो अतिथिः अतिथिः शिवः शिवो नः न इति नः आपो देवीः देवीः प्रति प्रतिगृह्णीत गृह्णीत भस्म भस्मैतत् एतत् स्योने स्योने कृणुध्वं कृणुध्वगुं सुरभौ सुरभावो उलोके लोक इति लोके तस्मै नमन्तां नमन्तां जनयः जनयः सुपत्नीः सुपत्नीर्माता। सुपत्नीरिति सुपत्नीः। मातेव इव पुत्रं पुत्रं बिभृता बिभृतासु स्वेनम् एनमित्येनम् अप्स्वग्ने अप्सित्यपसु अग्ने सधिः सधिष्टव तव सः सौषधीः ओषधीरनो अनुरुध्यसे रुध्यस इति रुध्यसे। गर्भे सन् संजायसे जायसे पुनः पुनरिति पुनः। गर्भो असि अस्योषधीनाम् ओषधीनां गर्भः गर्भो वनस्पतीनां वनस्पतीनामिति वनस्पतीनां गर्भो विश्वस्य विश्वस्य भूतस्य भूतस्याग्ने अग्ने गर्भः गर्भो अपाम् अपामसि असीत्यसि। प्रसद्य भस्मना प्रसद्येति प्रासद्य भस्मना योनिम् योनिमपः अपश्च च पृथिवीम् पृथिवीमग्ने अग्नित्यग्ने सगुंसृज्य मातृभिः सगुंसृज्येति संसृज्य मातृभिस्त्वं मातृभिरिति मातृभिः त्वं ज्योतिष्मान् ज्योतिष्मान् पुनः पुनरा आसदः असद इत्यसदः पुनरासद्य आसद्य सदनम् आसद्येत्यासद्य सदनमपः अपश्च च पृथिवीम् पृथिवीमग्ने अग्न इत्यग्ने शेषे मातुः मातुर्यथा यथोपस्थे उपस्थे सः उपस्थ इत्युपास्थे। साग्निम् अस्यागं शिवतमः शिवतम इति शिवतमः। पुनरूर्जा ऊर्जानि निवर्तस्व वर्तस्व पुनः पुनरग्ने अग्न ईशा ईशायुषा आयुषेत्यायुषा। पुनर्नः नः पाहि पाहि विश्वतः विश्वत इति विश्वतः। सह रय्या रय्यानि निवर्तस्व वर्तस्वाग्ने अग्ने पिन्वस्व पिन्वस्व धारया धारयेति धारया। विश्वप्स्रिया विश्वतः विश्वप्स्रियेति विश्वाप्स्रिया। विश्वतस्परि परीति परि पुनस्त्वा त्वादित्याः आदित्या रुद्राः रुद्रा वसवः वसवः समिन्धताम् इन्धताम् पुनः पुनर्ब्रह्माणः ब्रह्माणो वसुनीथ वसुनीथ यज्ञैः वसुनीथेति वसुनीथ यज्ञैरिति यज्ञैः। घृतेन त्वं त्वं तनुवः तनुवो वर्धयस्व वर्धयस्व सत्याः सत्याः सन्तु सन्तु यजमानस्य यजमानस्य कामाः कामा इति कामाः। बोधानः नो अस्य अस्य वचसः वचसो यविष्ठा यविष्ठमगुंहिष्ठस्य मगुंहिष्ठस्य प्रभृतस्य प्रभृतस्य स्वधावः प्रभृतस्येति प्राभृतस्य स्वधाव इति स्वधावः। पीयति त्वः त्वो अनु अनुत्वः त्वो गृणाति गृणाति वन्दारुः वन्दारुस्ते ते तनुवम् तनुवम् वन्दे वन्दे अग्ने अग्न इत्यग्ने। सबोधि बोधि सूरिः सूरिर्मघवा मघवा वसुदावा मघवेति मघवा वसुदावा वसुपतिः। वसुदावेति वसुदावा वसुपतिरिति वसुपतिः युयोऽध्यस्मत् अस्मद्वेषागुंसि द्वेषागुंसीति द्वेषागुंसि अपेता हितवी वीता हितवी विच च सर्पता सर्पतातः अतो ये येऽत्र अत्र स्थ पुराणाः पुराणा ये च नूतनाः नूतना इति नूतनाः अदादिदम् इदं यमः यमोऽवसानम् अवसानं पृथिव्याः अवसानमित्यवसानम् पृथिव्या अक्रन्निमम् इमं पितरः पितरो लोकम् लोकमस्मै अस्मा इत्यस्मै अग्नेर्भस्म भस्मासि अस्यग्नेः अग्नेः पुरीषम् पुरीषमसि असि संज्ञानम् संज्ञानमसि संज्ञानमिति संज्ञानम् असि कामधरणम् कामधरणं मयि कामधरणमिति कामधरणं मयि ते कामधरणम् कामधरणं भूयात् कामधरणमिति कामधरणं भूयादिति भूयात् संयाः यावः वः प्रियाः प्रियास्तनुवः तनुवः संप्रिया प्रिया हृदयानि हृदयानि वः व इति वः आत्मा वः वो अस्तु अस्तु संप्रियः संप्रियः संप्रियाः संप्रिय इति संप्रियः संप्रियास्तनुवः संप्रिया इति संप्रियाः तनुवो मम ममेति मम अयगुंसः सो अग्निः अग्निर्यस्मिन् यस्मिन् सोमम् सोममिन्द्रः इन्द्रः सुतम् सुतम् दधे दधे जठरे जठरे वावशानः वावशान इति वावशानः सहस्रियं वाजम् वाजमत्यम् अप्यन्न न सप्तिम् सप्तिगं ससवान् ससवान् सन् ससवानिति ससवान् सन् स्तूयसे स्तूयसे जातवेदः जातवेद इति जातवेदः अग्ने दिवः दिवो अर्णम् अर्णमच्छा अच्छा जिगासि जिगास्यच्छा अच्छा देवान् देवागुं ओचिषे ओचिषे धिष्णियाः धिष्णिया ये य इति ये याः परस्तात् परस्ताद्रोचने रोचने सूर्यस्य सूर्यस्य याः याश्च चावस्तात् अवस्तादुपतिष्ठन्ते उपतिष्ठन्त आपः उपतिष्ठन्त इत्युपतिष्ठन्ते आप इत्यापः अग्ने यत् यत्ते ते दिवि दिवि वर्चः वर्चः पृथिव्यां यत् यदोषधीषु ओषधीष्वप्सु अप्सु वा अप्स्वित्यपोऽसु वा यजत्रा यजत्रेति यजत्रा येनान्तरिक्षम् अन्तरिक्षमुरु उर्वाततन्थ आततन्थ त्वेषः आततन्थेत्या ततन्थ त्वेषः सः स भानुः भानुर्णवः अर्णवो नृचक्षाः नृचक्षा इति नृचक्षाः पुरीष्यासो अग्नयः अग्नयः प्रावणेभिः प्रावणेभिः सजोषसः प्रावणेभिरिति प्रावणेभिः सजोषस इति सा जोषसः जुषन्तागुं हव्यम्। हव्यमाहुतम् आहुतमनमीवाः आहुतमित्याहुतम् अनमीवा इषः इषो महीः महीरिति महीः इडामग्ने अग्ने पुरुदगुंसम् पुरुदगुंसगुंसनिम् पुरुदगुंसमिति पुरुदगुंसम् सनिङ्गोः गोः शश्वत्तमगुं हवमानाय शश्वत्तममिति शश्वत्तमम् हवमानाय साध साधेति साध स्यान्नः नः सूनुः सूनुस्तनयः तनयो विजावाग्नेः विजावेति विजावा अग्ने सा ते सुमतिः सुमतिर्भूतो सुमतिरिति सुमतिः भूत्वस्मे अस्मे इत्यस्मे अयन्ते ते योनिः योनिर्ऋत्विजः ऋत्विजो यतः यतो जातः जातो अरोचथाः अरोचथा इत्यरोचथाः तञ्जानन् जानन्नग्ने अग्ना आरोह रोहाथ अथानः नो वर्धया वर्धया रयिम् रयिमिति रयिम् चिदसि असि तया तया देवतया देवतयाङ्गिरस्वद् अङ्गिरस्वद्ध्रुवा ध्रुवा सीता सीत परिचित् परिचिदसि परिचिदिति परिचित् असि तया तया देवतया देवतयाङ्गिरस्वद् अङ्गिरस्वद्ध्रुवा ध्रुवा सीता सीतलोकम् लोकम् वृण वृणछिद्रम् छिद्रम् वृण वृणाथो अथो सीता अथो इत्यथो सीत शिवा शिवा त्वम् त्वमिति त्वम् इन्द्राग्नी त्वा इन्द्राग्नी इति इन्द्र अग्नि वा बृहस्पतिः बृहस्पतिरस्मिन् अस्मिन् योनौ योनावसीषदन् असीषदन्नित्यसीषदन् तास्य अस्य सूददोहसः सूददोहसः सोमम् सूददोहस इति सूददोहसः सोमग्नः श्रीणन्ति श्रीणन्ति पृश्नयः पृश्नय इति पृश्नयः जन्मन् देवानां देवानां विषः विषस्त्रिषु त्रिष्वा आरोचने रोचने दिवः दिव इति दिवः समितम् इदगुंसम् सङ्कल्पेथाम् कल्पेथागुंसं प्रियौ सम्प्रियौ रोजिष्णो सम्प्रियाविति सम्प्रियौ रोजिष्णो सुमनस्य मानौ रोजिष्णो इति रोजिष्णो सुमनस्य मानाविति सुमनस्य मानौ इषमूर्जम् ऊर्जमभि अभिसंवसानौ संवसानौ संवसानाविति संवसानौ संवां मनागुंसि मनागुंसि संव्रता व्रता समो उचित्तानि चित्तान्या आकरम् अकरमित्यकरम् अग्ने पुरीष्य पुरीष्याधिपाः अधिपा भव अधिपा इत्यधिपाः भवा त्वम् त्वमिनः न इति नः इषमूर्जम् ऊर्जं यजमानाय यजमानाय धेहि धेहीति धेहि पुरीष्यस्त्वम् त्वमग्ने अग्ने रयिमान् रयिमान् पुष्टिमान् रयिमानिति रयिमान् पुष्टिमागुम् असि पुष्टिमानिति पुष्टिमान् असीत्यसि शिवाः कृत्वा कृत्वा दिशः दिशः सर्वाः सर्वाः स्वां स्वां योनिम् योनिमिह इह आसदः असद इत्यसदः। भवतन्नः नः समनसौ समनसौ समोकसौ समनसा विदिशा मनसौ समोकसावरेपसौ समोकसा विदिशम् ओकसौ अरेपसा विद्यरेपसौ मा यज्ञम् यज्ञगुं हिगुं सिष्टम् मा यज्ञपतिम् जातवेदसौ यज्ञपतिमिति यज्ञापतिम् जातवेदसौ शिवौ जातवेदसाविति जातवेदसौ शिवौ भवतमद्य अद्य नः न इति नः मातेव इव पुत्रम् पृथिवी पुरीष्यमग्निम् अग्निज्ञस्वे स्वे योनौ योनावभाः अभारुखा उखेत्युखा तां विश्वैः विश्वैर्देवैः देवैर्ऋतुभिः ऋतुभिः संविधानः ऋतुभिरित्यर्तोभिः संविधानः प्रजापतिः संविधान इति संविधानः प्रजापतिर्विश्वकर्मा प्रजापतिरिति प्रजापतिः विश्वकर्मा विश्वकर्मेति विश्वकर्मा विमुञ्चतु मुञ्चत्विति मुञ्चतु यदस्य अस्य पारे रजसः शुक्रं ज्योतिः ज्योतिरजायत अजायतेत्यजायत तन्नः नः पर्षदति अदिद्विषः दिशोऽग्नेः अग्ने वैश्वानर स्वाहा स्वाहेति स्वाहा नमस्सु सुते ते निरुडते विश्वरूपे निरुडत इति निरुडते विश्वरूपे यस्मयम् विश्वरूप इति विश्वरूपे अयस्मयम् विचृता श्रुता बन्धमेतम् एतमित्येतम् यमेन त्वम् यम्या संविधानोत्तमम् संविधानेति संविधाना उत्तमन्नाकम् उत्तममित्यतमम् नाकमधि अधिरोहय रोहयेमम् इममितीमम् यत्ते ते देवी निर्ऋतिः निर्ऋतिरापबन्ध निर्ऋतिरिति निःऋतिः आपबन्धदाम आपबन्धेर्यापबन्ध दाम ग्रीवास्वविचर्त्यम् अविचर्त्यमित्यविचर्त्यम् इदं ते तत् तद्वि विष्यामि स्याम्यायुषः आयुषो न मध्यात् मध्यादथ तथा जीवः पितुमद्धि अद्धि प्रमुक्त इति प्रमुक्तः यस्यास्ते ते अस्याः क्रूर आसन् जुहोम्येषाम् एषाम् बन्धानामवसर्जनाय अवसर्जनायेत्यवसर्जनाय भूमिरिति इति त्वा जना विदुः विदुर्निरृतिः निरृतिरिति निरृतिरिति निःऋतिः इति त्वा अहं परिवेद वेद विश्वतः विश्वत इति विश्वतः असन्वन्तमयजमानम् अयजमानमिच्छा इच्छस्तेनस्य स्तेनस्येद्याम् इद्याम् तस्करस्यानु अन्वेषि एषीत्येषि अन्यमस्मत् अस्मदिच्छा इच्छसा सा ते। त इत्या नमः नमो देवी देवि निरृते तुभ्यम् निरृत इति निरृते तुभ्यमस्तु अस्त्वित्यस्तु देवीमहम् अहं निरृतिं वन्दमानः निरृतिमिति निरृतिम् वन्दमानः पिता पितेव इव पुत्रं दशये वचोभिः वचोभिरिति वचःभिः विश्वस्य या जायमानस्य वेद शिरः शिरः प्रति शिरः इति शिरः प्रति सूरीवि विचष्टे चष्ट इति चष्टे निवेशनः संगमनः निवेशन इति निवेशनः संगमनो वसूनां संगमन इति संगमनः वसूनां विश्वा रूपाभि अभिचष्टे चष्टे शचीभिरिति शचीभिः देव इव सविता सत्यधर्मा सत्यधर्मेन्द्रः सत्यधर्मेति सत्यधर्मा इन्द्रो न तस्थौ समरे पथीनां समर इति समरे पथीनामिति पथीनां संवरत्राः वरत्रा दधातन निराहावान् आहावान् कृणोतन आहावानित्याहावान् कृणोतनेति कृणोतन सिञ्चामः अवटमुद्रिणम् उद्रिणं वयं विश्वाः अहादस्तम् हदस्तमक्षितम् अक्षितमित्यक्षितम् निष्कृताहावमवटम् निष्कृताहावमिति निष्कृता आहावम् अवटगुं सुवरत्रगुं सुषेचनम् सुवरत्रमिति सुवरत्रम् सुषेचनमिति सुसेचनम् उद्रिणगुं सिञ्चे अक्षितम् अक्षितमित्यक्षितम् सीरा युञ्जन्ति कवयो युगावि वितन्वते तन्वते पृथगिति पृथक् धीरा देवेषु सुम्नयेति सुम्नया युनक्त सीरावि वियुगा युगा तनोत कृते योनौ वपतेह इह बीजमिति बीजम् गिरा च सृष्टिः सभराः असत् सभरा इति सभराः असन्नः नो नेदीयः इत् शृण्या पक्वमा आयत् अयदित्ययत् लाङ्गलं पवीरवगुं सुषेवगुं सुमतित्सरु सुषेवमिति सुषेवम् सुमतित्सर्विति सुमतित्सरु उदित् इत्कृषति गामविम् अविं प्रभर्यम् च प्रभर्यमिति प्रभर्यम् च पीवरीमिति पीवरीम् प्रस्थावद्रथवाहनम् प्रस्थावदिति प्रस्थावत् रथवाहनमिति रथवाहनम् शुनन्नः नः फालावि वितुदन्तो तुदन्तु भूमिगं शुनम् कीनाशाः अभियन्तो यन्तु वाहानिति वाहान्। शुनं पर्जन्यः पर्जन्यो मधुना मधुना पयोभिः पयोभिः शुनासीरा पयोभिरिति पयःभिः शुनासीरा शुनं शुनमस्मासु अस्मासु धत्तं धत्तमिति धत्तं कामं कामदुघे कामदुघे धुक्ष्वा कामदुघ इति कामदुघे धुक्ष्वमित्राय मित्राय वरुणाय वरुणाय च चेति च इन्द्रायाग्नये अग्नये पूष्णे पूष्ण ओषधीभ्यः ओषधीभ्यः प्रजाभ्यः ओषधीभ्य इत्योषधीभ्यः प्रजाभ्य इति प्रजाभ्यः घृतेन सीताः सीता मधुना मधुना समक्ता समक्ता विश्वैः समक्तेति समक्ता विश्वैर्देवैः देवैरनुमता अनुमता मरुद्भिः अनुमतेत्यनुमताः मरुद्भिरिति मरुद्भिः ऊर्जस्वती पयसा पयसा पिन्वमाना पिन्वमानास्मान् अस्मान् सीते सीते पयसा पयसाभ्याववृत्स्व अभ्याववृत्स्वेत्यभि आववृत्स्व या जाताः जाता ओषधयः ओषधयो देवेभ्यः देवेभ्यस्त्रियुगम् त्रियुगम् पुरा त्रियुगमिति त्रियुगम् पुरेति पुरा मन्दामि बभ्रूणाम् बभ्रूणामहम् अहगुं शतं शतं धामानि धामानि सप्त सप्त च चेति च शतं वः वो अम्ब अम्ब धामानि धामानि सहस्रम् सहस्रमुत उत वः वो रुहः रुह इति रुहः अथा शतक्रत्वः शतक्रत्वो यूयम् शतक्रत्व इति शतक्रत्वः यूयमिमम् इमं मे मे अगदम् अगदम् कृता कृतेति कृता पुष्पावतीः प्रसोवतीः पुष्पावतीरिति पुष्पावतीः प्रसोवतीः फलिनीः प्रसोवतीरिति प्रासोवतीः फलिनीरफलाः अफला उत उतेत्युत अश्वा इव इव सजित्वरीः सजित्वरीर्वीरुधः सजित्वरीरिति साजित्वरीः वीरुधः पारयिष्णवः पारयिष्णव इति पारयिष्णवः ओषधीरिति इति मातरः मातरस्तत् तद्वः वो देवीः देवीरुप उपब्रुवे ब्रुव इति ब्रुवे रपागुंसि विघ्नतीः विघ्नतीरित विघ्नतीरिति विघ्नतीः इतरपः रपश्चातयमानाः चातयमाना इति चातयमानाः अश्वत्थे वः वो निषदनम् निषदनम् पर्णे निषदनमिति निषदनम् पर्णे वः वो वसतिः वसतिः कृता कृतेति कृता गोभाज इति गोभाजः इत्किल किलासथ असथ यत् यत्सनवथ सनवथ पूरुषम् पूरुषमिति पूरुषम् यदहम् अहम् वाजयन् वाजयन्निमाः इमा ओषधीः ओषधीर्हस्ते हस्त आदधे आदध इत्यादधे आग्रायक्ष्मस्य यक्ष्मस्य नश्यति नश्यसि पुरा पुरा जीवगृभः जीवगृभो यथा जीवगृभ इति जीवगृभः यथेति यथा यतोषधयः ओषधयः सङ्गच्छन्ते सङ्गच्छन्ते राजानः सङ्गच्छन्त इति सङ्गच्छन्ते राजानः समितौ। समिताविव समिताविति संवितौ इवेतीव विप्रः सः स उच्यते उच्यते भिषक् भिषग्रक्षोहा रक्षोहामेव चातनः रक्षोहेति रक्षः हा अमेव चातन इत्यमेव चातनः निष्कृतिर्नाम निष्कृतिरिति निः कृतिः नाम वः वो माता माताथा अथा यूयं यो यज्ञस्था स्थ संकृतिः संकृतिरिति संकृतिः सराः पदत्रिणीः पदत्रिणीः स्थन स्थन यत् यदामयति आमयति निष्कृता कृतेति कृता अन्यावः वो अन्याम् अन्यामवतो अवत्वन्या अन्यान्यस्याः अन्यस्या उपावता अवतेत्यवता ताः सर्वाः सर्वा ओषधयः ओषधयः संविदानाः संविदाना इदं संविदाना इति संविदानाः इदं मे प्रावत अवतावचः वच इति वचः उच्छुष्माः सुष्मा ओषधीनां गावः गावो गोष्ठात् गोष्ठादिव गोष्ठादिति गोष्ठात् इवेरते ईरत इतीरते धनगुं सनिष्यन्तीनामात्मानम् आत्मानं तव तव पूरुष पूरुषेति पूरुष अतिविश्वाः विश्वाः परिष्ठाः परिष्ठास्तेनः स्तेना इति परिष्ठाः स्तेन इव व्रजम् व्रजमक्रमुः अक्रमुरित्यक्रमुः ओषधयः प्राचुच्यवुः अचुच्यवुर्यत् यत्किं किञ्च च तनुवा तनुवागुं रपः रप इति रपः यास्ते तातस्थुः आतस्थुरात्मानम् आतस्थुरित्यातस्थुः आत्मानं याः तव पूरुष विविशुः आविविशुः परुः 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 परुरित्याह विविशुः परुः परुरिति परुः परुः तास्ते ते यक्ष्मं विबाधन्ताम् बाधन्तामुग्रः उग्रो मध्यमशीः मध्यमशीरिव मध्यमशीरिति मध्यमाशीः इवेतीव साकं यक्ष्म यक्ष्म प्रपत पतश्येनेन श्येनेन किकिदीविना किकिदीविनेति किकिदीविना साकं वातस्य वातस्य ध्राज्या साकं साकं नश्य निहाकया निहाकयेति निहाकया अश्वावतीं सोमवतीम् अश्वावतीमित्यश्वावतीम् सोमवतीमूर्जयन्तीम् सोमवतीमिति सोमवतीम् ऊर्जयन्तीमुदोजसम् उदोजसमित्युत ओजसम् आवित्सि वित्सि सर्वाः सर्वा ओषधीः ओषधीरस्मै अस्मा अरिष्टतातये अरिष्टतातय इत्यरिष्टतातये याः फलिनीः फलिनीर्याः या अफलाः अफला पुष्पाः अपुष्पायाः याश्च च पुष्पिणीः पुष्पिणीरिति पुष्पिणीः बृहस्पति प्रसूतास्ताः बृहस्पति प्रसूता इति बृहस्पति प्रसूताः तानः। नो मुञ्चन्तु मुञ्चन्त्वगुंहसः अगुंहस इत्यगुंहसः। यास्तोषधयः ओषधयः सोमराज्ञीः सोमराज्ञीः प्रविष्टाः सोमराज्ञीरिति सोमराज्ञीः प्रविष्टाः पृथिवीम् प्रविष्टा इति प्रविष्टाः पृथिवीमनो अन्वित्यनो तासां त्वं त्वमसि अस्युत्तमा उत्तमा प्र उत्तमेत्युत्तमा प्रणः नो जीवातवे जीवातवे सुवा सुवेति सुवा अवपदन्तेरवदन् अवपदन्तेरित्यवपदन्तेः अवदन् दिवः दिव ओषधयः ओषधयः परि परीति परि यञ्जीवम् जीवमश्नवामहै अश्नवामहै न सः सरिष्यादि ऋष्यादि पूरुषः पूरुष इति पूरुषः। याश्च चेदम् इदमुपशृण्वन्ति उपशृण्वन्ति याः उपशृण्वन्तीत्युपशृण्वन्ति याश्च च दूरं दूरं परागताः परागता इति परागताः इह संगत्य संगत्यताः संगत्येति संगत्य ताः सर्वाः सर्वा अस्मै अस्मै दत्त भेषजम् भेषजमिति भेषजम् मा वः वो ऋषत् ऋषत् खनिता खनिता यस्मै यस्मै च चाहम् अहं खनामि खनामि वः व इति वः द्विपच्चतुष्पद् द्विपदिति द्विपद् चतुष्पदस्माकम् चतुष्पदिति चतुःपद् अस्माकं सर्वम् सर्वमस्तु अस्त्वनातुरम् अनातुरमित्यनातुरम् ओषधयः संवदन्ते वदन्ते सोमेन सोमेन सह सह राज्ञा राज्ञेति राज्ञा यस्मै करोति करोति ब्राह्मणः ब्राह्मणस्तं तगुं राजन् राजन् पारयामसि पारयामसीति पारयामसि। पुनर्मामैत्विन्द्रियम् पुनरायुः पुनर्भगः पुनर्ब्राह्मणमैतु मा पुनर्द्रविणमैतु मा यन्मेद्यरेतः पृथिवीमस्कान् यदोषधीरप्यसरद्यदापः इदं तत्पुनराददे दीर्घायुत्वाय वर्चसे यन्मे रेतः प्रसिच्यते यन्म आजायते पुनः तेन माममृतं कुरु तेन सुप्रजसं कुरु। श्रियः कान्ताय कल्याणनिधये।